ओम श्रीमन्महागणाधिपतये नमः। ओम सुमगच्चे कदन्तत्सकविलोकतकन्निकाः लम्बोदरच्च विकटोऽङ्गराजो गणाधिप सोमकेतो गणाधिश्यां पालचन्द्रो गणानां ववर्णो शुभकृतो हेरम्बा स्कन्दपूर्वजाः षोडशेतान्नाभानि दामे विद्यारूपाहेता प्रवेशे सग्रामे सर्वकार्यसिद्धि श्रीमन्महागणाधिपतये नमः। आनन्दशतकोटि नमस्कारान् समर्पयामि। ओम श्रीमन्महागणाधिपतये नमः। जय बोलो विघ्नेश्वर भगवान की जय। ओम गं गणपतये नमः। ओम श्रीमन्महागणाधिपतये नमः। ओम अम्बा शाम्भवी चन्द्रमौले रभला पन्नमा पार्वती काली हैमावती शिवा प्रणिनी कात्यायिनी भैरवी सावित्री नवयनो शुभकरी साम्राज लक्ष्मीपदा चिद्रोपी प्रदेवता भगवती श्रीराजराजेश्वरी। ओम श्रीमन्महादेव्यै नमः। ओम श्री राजराजेश्वरी माताये नमः। ओम श्री ललिताम्बिका देवताये नमः। ध्यायामि ध्यानो समर्पयामि। ओम क्षीरोदार्णवसम्भूते कमले कमलाले सुस्थिरो मे गे सुरासुरनमस्तुते। ओम श्री ललिताम्बिका देवताये नमः। नमस्कारान् समर्पयामि। ओम हिरण्यवर्णां हरिणीं सुवर्णां चन्द्रामिरण्मीं लक्ष्मीं जातवेदो वः साङ्गां सायुधां सवाहनां सवर्ता पुत्रपरिवार समेतां श्रीललिताम्बिका देवताये नमः। आवाहयामि आसनं समर्पयामि। ओम ऐं ह्रीं श्रीं श्रीललिताम्बिका देवताये नमः। पाद्योपाध्यानं समर्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। आस्तयो आर्घं समर्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। शुद्धोदकस्नानं समर्पयामि। स्नानान्तरं आचमनीयं समर्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। अयवस्त्रान् समर्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। अयवस्त्रान् समर्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। यज्ञोपवीतान् समर्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। श्रीगन्धान् परिकल्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। कुङ्कुमचूर्णानं परिकल्पयामि। ओम ऐं ह्रीं श्रीं ललिताम्बिका देवताये नमः। कुङ्कुमचूर्णानं परिकल्पयामि। ओम श्री महादेव्यै नमः। ओम श्री सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। ओम ऐं ह्रीं श्रीं शिवाय नमः। ओम ऐं ह्रीं श्रीं भवानी नमः। ओम ऐं ह्रीं श्रीं कल्याणी नमः। ओम ऐं ह्रीं श्रीं महागौरी नमः। ओम
ऐं ह्रीं श्रीं महाकाले नमः ॐ ऐं ह्रीं श्रीं शिवप्रियायै नमः ॐ ऐं ह्रीं श्रीं कात्यायनी नमः ॐ ऐं ह्रीं श्रीं महादेवे नमः ॐ ऐं ह्रीं श्रीं दुर्गायै नमः ॐ ऐं ह्रीं श्रीं चण्डिकायै नमः ॐ ऐं ह्रीं श्रीं भवायै नमः ॐ ऐं ह्रीं श्रीं चन्द्रचूडायै नमः ॐ ऐं ह्रीं श्रीं चन्द्रमुख्यै नमः ॐ ऐं ह्रीं श्रीं चन्द्रमण्डलवासिन्यै नमः ॐ ऐं ह्रीं श्रीं चन्द्रहासकाराय नमः ॐ ऐं ह्रीं श्रीं चन्द्रहासिन्यै नमः ॐ ऐं ह्रीं श्रीं चन्द्रकोटिवाय नमः ॐ ऐं ह्रीं श्रीं चन्द्रपाय नमः ॐ ऐं ह्रीं श्रीं चित्कलाय नमः ॐ ऐं ह्रीं श्रीं नित्याय नमः ॐ ऐं ह्रीं श्रीं निर्मलाय नमः ॐ ऐं ह्रीं श्रीं निष्कलाय नमः ॐ ऐं ह्रीं श्रीं कलाय नमः ॐ ऐं ह्रीं श्रीं भव्याय नमः ॐ ऐं ह्रीं श्रीं भवप्रियाय नमः ॐ ऐं ह्रीं श्रीं भव्यरूपिणी नमः ॐ ऐं ह्रीं श्रीं गुणवासिनी नमः ॐ ऐं ह्रीं श्रीं कविप्रियाय नमः ॐ ऐं ह्रीं श्रीं कमलाय नमः ॐ ऐं ह्रीं श्रीं कामदाय नमः ॐ ऐं ह्रीं श्रीं कामरूपिणी नमः ॐ ऐं ह्रीं श्रीं कारुण्यसागराय नमः ॐ ऐं ह्रीं श्रीं काली नमः ॐ ऐं ह्रीं श्रीं संसारार्णवर्ताकाय नमः ॐ ऐं ह्रीं श्रीं दुर्भाय नमः ॐ ऐं ह्रीं श्रीं तुष्टभयदाय नमः ॐ ऐं ह्रीं श्रीं दुर्जयाय नमः ॐ ऐं ह्रीं श्रीं द्रुतभराय नमः ॐ ऐं ह्रीं श्रीं ललिताय नमः ॐ ऐं ह्रीं श्रीं राजदाय नमः ॐ ऐं ह्रीं श्रीं सिद्धाय नमः ॐ ऐं ह्रीं श्रीं सिद्धदायिनी नमः ॐ ऐं ह्रीं श्रीं शर्मदाय नमः ॐ ऐं ह्रीं श्रीं शान्त्यै नमः ॐ ऐं ह्रीं श्रीं अव्यक्ताय नमः ॐ ऐं ह्रीं श्रीं शङ्खकुण्डलमन्त्राय नमः ॐ ऐं ह्रीं श्रीं शारदाय नमः ॐ ऐं ह्रीं श्रीं शाङ्कर्ये नमः ॐ ऐं ह्रीं श्रीं साध्ये नमः ॐ ऐं ह्रीं श्रीं श्यामलाय नमः ॐ ऐं ह्रीं श्रीं कमलाकृत्ये नमः ॐ ऐं ह्रीं श्रीं पुष्पिन्ये नमः ॐ ऐं ह्रीं श्रीं पुष्पबाणवाय नमः ॐ ऐं ह्रीं श्रीं कमलाय नमः ॐ ऐं ह्रीं श्रीं कमलासनाय नमः ॐ ऐं ह्रीं श्रीं पञ्चभानुस्ताय नमः ॐ ऐं ह्रीं श्रीं पञ्चवर्णरूपिणी नमः ॐ ऐं ह्रीं श्रीं सरस्वत्यै नमः ॐ ऐं ह्रीं श्रीं पञ्चम्यै नमः ॐ ऐं ह्रीं श्रीं परमाय नमः ॐ ऐं ह्रीं श्रीं लक्ष्म्यै नमः ॐ ऐं ह्रीं श्रीं पावन्ये नमः ॐ ऐं ह्रीं श्रीं पापहरिण्ये नमः ॐ ऐं ह्रीं श्रीं सर्वज्ञाय नमः ॐ ऐं ह्रीं श्रीं वृषभारूढाय नमः ॐ ऐं ह्रीं श्रीं सर्वरोगविशाकर्ये नमः ॐ ऐं ह्रीं श्रीं सर्वस्वतन्त्राय नमः ॐ ऐं ह्रीं श्रीं सर्वैश्वर्ये नमः ॐ ऐं ह्रीं श्रीं सर्वमङ्गलकारिणी नमः ॐ ऐं ह्रीं श्रीं निरवध्याय नमः ॐ ऐं ह्रीं श्रीं निरवधाय नमः ॐ ऐं ह्रीं श्रीं निर्मलाय नमः ॐ ऐं ह्रीं श्रीं नित्यतायात्मकाय नमः ॐ ऐं ह्रीं श्रीं निर्मदाय नमः ॐ ऐं ह्रीं श्रीं नीताचाराय नमः
ओम ऐं ह्रीं श्रीं निष्कमाय नमः ओम ऐं ह्रीं श्रीं निगमालयाय नमः ओम ऐं ह्रीं श्रीं अनादिबोधाय नमः ओम ऐं ह्रीं श्रीं ब्राह्मण्ये नमः ओम ऐं ह्रीं श्रीं कौमार्ये नमः ओम ऐं ह्रीं श्रीं गुरुरूपिण्ये नमः ओम ऐं ह्रीं श्रीं वैष्णव्ये नमः ओम ऐं ह्रीं श्रीं समयाचाराय नमः ओम ऐं ह्रीं श्रीं कालिन्ये नमः ओम ऐं ह्रीं श्रीं कुलदेवताय नमः ओम ऐं ह्रीं श्रीं सामगानप्रियाय नमः ओम ऐं ह्रीं श्रीं सर्ववेदरूपाय नमः ओम ऐं ह्रीं श्रीं सरस्वत्यै नमः ओम ऐं ह्रीं श्रीं अन्धर्मागाप्रियानन्दाय नमः ओम ऐं ह्रीं श्रीं बहिर्ज्ञावर्ताय नमः ओम ऐं ह्रीं श्रीं वीणगानसानन्दाय नमः ओम ऐं ह्रीं श्रीं अर्धोन्मिलितालोचनाय नमः ओम ऐं ह्रीं श्रीं दिव्यचन्दनाधिपतये नमः ओम ऐं ह्रीं श्रीं सर्वसाम्राज्यरूपिण्ये नमः ओम ऐं ह्रीं श्रीं तरंगीकृत साभांग विक्षिरक्षित सज्जराये नमः ओम ऐं ह्रीं श्रीं सुधापानसमुद्रीराय नमः ओम ऐं ह्रीं श्रीं हीलामोहितादूषिण्ये नमः ओम ऐं ह्रीं श्रीं मदङ्गं सम्पूज्याय नमः ओम ऐं ह्रीं श्रीं मदङ्गकुलभूषणाय नमः ओम ऐं ह्रीं श्रीं मकुटाङ्गामन्दिराय नमः ओम ऐं ह्रीं श्रीं मेघलाधामाय नमः ओम ऐं ह्रीं उर्मिकाकिनीर्तकङ्कणादि परिवृताय नमः ओम ऐं ह्रीं श्रीं मल्लिका मालती कुन्दमन्दारास्तमस्तकाय नमः ओम ऐं ह्रीं श्रीं ताम्बूलकभलोदं च कपोलतलशोभिन्ये नमः ओम ऐं ह्रीं श्रीं त्रिमूर्तिरूपाय ओम त्रिलोक्यमोहन तनुप्रभाये नमः ओम ऐं ह्रीं श्रीं श्रीमत् चक्राधारगिरि साम्राज्यरूपिणी नमः जय बोलो लता भवानी माता की जय श्रीमात्रे नमः अखिलांडकांडे ब्रह्मांडनायकी आदिपराशक्ति श्री भुवनेश्वरी श्री माता श्री महारानी श्री राजराजेश्वरी जय